अथाष्टाविंशः सर्गः। निहतम् दूषणम् दृष्ट्वा रणे त्रिशिरसा सह खरस्याप्यभवत्रासो दृष्ट्वा रामस्य विक्रमम् स दृष्ट्वा राक्षसम् सैन्यमविषह्यम् महाबलम् हतमेकेन रामेण दूषणस्त्रिशिरा अपि तद्बलम् हतभूयिष्ठम् विमनाः प्रेक्ष्य राक्षसः आससादखरो रामम् नमुचिर्वासवम् यथा विकृष्य बलवच्चापम् नाराचान् रक्तभोजनान् खरश्चिक्षेप रामाय क्रुद्धानाशीविषानिव ज्याम् विधुन्वन्सु बहुशः शिक्षयास्त्राणि दर्शयन् चचार समरे मार्गान् छरैरथगतः खरः स सर्वाश्च दिशो बाणैः प्रदिशश्च महारथः पूरयामास तम् दृष्ट्वा रामोऽपि सुमहद्धनुः ससायकैर्दुर्विषहैर्विस्फुलिङ्गैरिवाग्निभिः नभश्चकाराविवरम् पर्जन्य इव वृष्टिभिः तद्बभूवशितैर्बाणैः खररामविसर्जितैः पर्याकाशमनाकाशम् सर्वतः शरसङ्कुलम् शरजालावृतः सूर्यो न तदा स्म प्रकाशते अन्योन्यवधसम्रम्भादुभयोः सम्प्रयुध्यतोः ततो नालीकनाराचैस्तीक्ष्णाग्रैश्च विकर्णिभिः आजघानरणे रामम् तोत्रैरिव महाद्विपम् तम् रथस्थम् धनुष्पाणिम् राक्षसम् पर्यवस्थितम् ददृशुः सर्वभूतानि पाशहस्तमिवान्तकम् हन्तारम् सर्वसैन्यस्य पौरुषे पर्यवस्थितम् परिश्रान्तम् महासत्त्वम् मेने रामम् खरस्तदा तम् सिंहमिव विक्रान्तम् सिंहविक्रान्तगामिनम् दृष्ट्वा नोद्विजते रामः सिंहः क्षुद्रमृगम् यथा ततः सूर्यनिकाशेन रथेन महता खरः आससादाथ तम् रामम् पतङ्ग इव पावकम् ततोऽस्य सशरम् चापम् मुष्टिदेशे महात्मनः खरश्चिच्छेद रामस्य दर्शयन् हस्तलाघवम् स पुनस्त्वपरान् सप्तशरानादाय मर्मणि निजघानरणे क्रुद्धः शक्राशनि समप्रभान् ततः शरसहस्रेण राममप्रतिमौजसम् अर्दयित्वा महानादम् ननादसमरे खरः ततस्तत्प्रहतम् बाणैः खरमुक्तैः सुपर्वभिः पवातकवचम् भूमौ रामस्यादित्यवर्चसम् सशरैरर्पितः क्रुद्धः सर्वगात्रेषु राघवः रराजसमरे रामो विधूमोऽग्निरिवज्ज्वलन् ततो गम्भीरनिर्ह्लादम् रामः शत्रुनिबर्हणः चकारान्ताय सरिपोः सज्यमन्यन्महद्धनुः सुमहद्वैष्णवम् यत्तदतिसृष्टम् महर्षिणा वरम् तद्धनुरुद्यम्य खरम् समभिधावत ततः कनकपुङ्खैस्तु शरैः सन्नतपर्वभिः चिच्छेद रामः सङ्क्रुद्धः खरस्य समरे ध्वजम् सदर्शनीयो बहुधा विच्छिन्नः काञ्चनोध्वजः जगामधरणीम् सूर्यो देवतानामिवाज्ञया तम् चतुर्भ्यः खरः क्रुद्धो रामम् गात्रेषु मार्गणैः विव्याधहृदि मर्मज्ञो मातङ्गमिव तोमरैः स रामो बहुभिर्बाणैः खरकार्मुकनिःसृतैः विद्धो रुधिरसिक्ताङ्गो बभूवरुषितो भृशम् स धनुर्धन्विनाम् श्रेष्ठः सङ्गह्य परमाहवे मुमोच परमेश्वासः षट्शरानभिलक्षितान् शिरस्येकेन बाणेन द्वाभ्याम् बाह्वोरथार्पयत् त्रिभिश्चन्द्रार्धवक्त्रैश्च वक्षस्यभिजघानः ततः पश्चान्महातेजा नाराचान् भास्करोपमान् जघानराक्षसम् क्रुद्धस्त्रयोदश शिलाशितान् रथस्य युगमेकेन चतुर्भिः शबलान् हयान् षष्ठेन च शिरः सङ्ख्ये चिच्छेदखरसारथेः त्रिभिस्त्रिवेणून् बलवान् द्वाभ्यामक्षम् महाबलः द्वादशेन तु बाणेन खरस्य सशरम् धनुः छित्त्वा वज्रनिकाशेन राघवः प्रहसन्निव
त्रयोदशेनेन्द्रसमो बिभेद समरेखरम् प्रभग्रधन्वा विरथो हताश्वो हतसारथिः गदापाणिरवप्लुत्य तस्थौ भूमौ खरस्तदा तत्कर्म रामस्य महारथस्य समेत्य देवाश्च महर्षयश्च अपूजयन् प्राञ्जलयः प्रहृष्टास्तदा विमानाग्रगताः समेताः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे 28 सर्गः।